गाथा एकदन्तु स्तुतिः। गृत्समदुवाच मदः सुरः प्रणम्यादौ परशुं यमसन्निभं तुष्टाव विविधैवाक्यैः शस्त्रं ब्रह्ममयं भयात्। मदासुरुवाच नमस्ते शस्त्रराजाय नमस्ते परशो महन् तेजः पुञ्जमयायैव कालकालाय ते नमः। एकदन्तस्य यदुर्यं स्वधर्मस्थापनात्मकं त्वमेव नात्र सन्देहो रक्ष मां शरणागतं। कालरूपसत्त्वमेवेह महाप्रलयसूचकः कः समर्थश्च ते वेग सहने देहधारकः। अथ स त्वां प्रणमाम्येव ज्योतिरूपं महाद्भुतं रक्ष मां भयभीतं वै शरणागतवत्सल। नमस्ते एकदन्ताय मायामायिकरूपिणे सदा ब्रह्ममयायैव गणेशाय नमो नमः। मुसकारूढरूपाय मुसकध्वजिने नमः। सर्वत्र संस्थितायैव बन्धहीनाय ते नमः। चतुर्बाहुधरायैव लम्बोदरस्वरूपिणे नाभिशेषाय वै तुभ्यं हेरम्बाय नमो नमः। चिन्तामणिधरायैव चित्तस्थाय गजानन नानाभूषणयुक्ताय गणाधिपतये नमः। अनन्तविभवायैव अनन्तमायाप्रचालक भक्तानन्तपदात्रे ते विघ्नेशाय नमो नमः। योगिनां योगदात्रे ते योगानां पतये नमः। युगाकारस्वरूपाय हैकदन्तप्रधारिणे मायाकारं शरीरं ते एकशब्दः प्रकथ्यते। दन्तः सत्तामय सत्र मस्तकस्ते नमो नमः। मायासत्ताविहीनसत्त्वं तयो योगधरस्तथा कस्तवां स्तोतुं समर्थः स्यादतस्ते वै नमो नमः। शरणागतपालाय शरणागतवत्सल पुनः पुनः सिद्धिबुद्धिपते तुभ्यं नमो नमः। रक्ष मामेकदन्तसत्त्वं शरणागतमञ्जसा भक्तं भावेन सम्प्राप्तं संसारात्तारयस्व च। गृत्समदुवाच मदः सुरः प्रणम्यादौ परशुं यमसन्निभं तुष्टाव विविधैवाक्यैः शस्त्रं ब्रह्ममयं भयात्। मदासुरुवाच नमस्ते शस्त्रराजाय नमस्ते परशो महन् तेजः पुञ्जमयायैव कालकालाय ते नमः। एकदन्तस्य यदुर्यं स्वधर्मस्थापनात्मकं त्वमेव नात्र सन्देहो रक्ष मां शरणागतं। कालरूपसत्त्वमेवेह महाप्रलयसूचकः कः समर्थश्च ते वेग सहने देहधारकः। अथ स त्वां प्रणमाम्येव ज्योतिरूपं महाद्भुतं। रक्ष मां भयभीतं वै शरणागतवत्सल। नमस्ते एकदन्ताय मायामायिकरूपिणे। सदा ब्रह्ममयायैव गणेशाय नमो नमः। मुसकारूढरूपाय मुसकध्वजिने नमः। सर्वत्र संस्थितायैव बन्धहीनाय ते नमः। चतुर्बाहुधरायैव लम्बोदरस्वरूपिणे। नाभिशेषाय वै तुभ्यं हेरम्बाय नमो नमः। चिन्तामणिधरायैव चित्तस्थाय गजानन। नानाभूषणयुक्ताय गणाधिपतये नमः। अनन्तविभवायैव अनन्तमायाप्रचालक। भक्तानन्तपदात्रे ते विघ्नेशाय नमो नमः। योगिनां योगदात्रे ते योगानां पतये नमः। युगाकारस्वरूपाय हैकदन्तप्रधारिणे। मायाकारं शरीरं ते एकशब्दः प्रकथ्यते। दन्तः सत्तामय सत्र मस्तकस्ते नमो नमः। मायासत्ताविहीनसत्त्वं तयो योगधरस्तथा। कस्तवां स्तोतुं समर्थः स्यादतस्ते वै नमो नमः। शरणागतपालाय शरणागतवत्सल। पुनः पुनः सिद्धिबुद्धिपते तुभ्यं नमो नमः। रक्ष मामेकदन्तसत्त्वं शरणागतमञ्जसा। भक्तं भावेन सम्प्राप्तं संसारात्तारयस्व च। गृत्समदुवाच मदः सुरः प्रणम्यादौ परशुं यमसन्निभं। तुष्टाव विविधैवाक्यैः शस्त्रं ब्रह्ममयं भयात्। मदासुरुवाच नमस्ते शस्त्रराजाय नमस्ते परशो महन्। तेजः पुञ्जमयायैव कालकालाय ते नमः। एकदन्तस्य यदुर्यं स्वधर्मस्थापनात्मकं। त्वमेव नात्र सन्देहो रक्ष मां शरणागतं। कालरूपसत्त्वमेवेह महाप्रलयसूचकः। कः समर्थश्च ते वेग सहने देहधारकः। अथ स त्वां प्रणमाम्येव ज्योतिरूपं महाद्भुतं। रक्ष मां भयभीतं वै शरणागतवत्सल। नमस्ते एकदन्ताय मायामायिकरूपिणे। सदा ब्रह्ममयायैव गणेशाय नमो नमः। मुसकारूढरूपाय मुसकध्वजिने नमः। सर्वत्र संस्थितायैव बन्धहीनाय ते नमः। चतुर्बाहुधरायैव लम्बोदरस्वरूपिणे। नाभिशेषाय वै तुभ्यं हेरम्बाय नमो नमः। चिन्तामणिधरायैव चित्तस्थाय गजानन। नानाभूषणयुक्ताय गणाधिपतये नमः। अनन्तविभवायैव अनन्तमायाप्रचालक भक्तानन्तपदात्रे ते विघ्नेशाय नमो नमः। योगिनां योगदात्रे ते योगानां पतये नमः। युगाकारस्वरूपाय हैकदन्तप्रधारिणे मायाकारं शरीरं ते एकशब्दः प्रकथ्यते। दन्तः सत्ता मे सत्र मस्तकस्ते नमो नमः। मायासत्ताविहीनसत्त्वं तयो योगधरस्तथा कस्तवां स्तोतुं समर्थः स्यादतस्ते वै नमो नमः। शरणागतपालाय शरणागतवत्सल पुनः पुनः सिद्धिबुद्धिपते तुभ्यं नमो नमः। रक्ष मामेकदन्तसत्त्वं शरणागतमञ्जसा भक्तं भावेन सम्प्राप्तं संसारात्तारयस्व च। गृत्समदुवाच मदः सुरः प्रणम्यादौ परशुं यमसन्निभं तुष्टाव विविधैवाक्यैः शस्त्रं ब्रह्ममयं भयात्। मदासुरुवाच नमस्ते शस्त्रराजाय नमस्ते परशो महन् तेजः पुञ्जमयायैव कालकालाय ते नमः। एकदन्तस्य यदुर्यं स्वधर्मस्थापनात्मकं त्वमेव नात्र सन्देहो रक्ष मां शरणागतं। कालरूपसत्त्वमेवेह महाप्रलयसूचकः कः समर्थश्च ते वेग सहने देहधारकः। अत सत्त्वां प्रणमाम्येव ज्योतिरूपं महाद्भुतं रक्ष मां भयभीतं वै शरणागतवत्सल। नमस्ते एकदन्ताय मायामायिकरूपिणे सदा ब्रह्ममयायैव गणेशाय नमो नमः। मुसकारूढरूपाय मुसकध्वजिने नमः। सर्वत्र संस्थितायैव बन्धहीनाय ते नमः। चतुर्बाहुधरायैव लम्बोदरस्वरूपिणे नाभिशेषाय वै तुभ्यं हिरम्बाय नमो नमः। चिन्तामणिधरायैव चित्तस्थाय गजानन नानाभूषणयुक्ताय गणाधिपतये नमः। अनन्तविभवायैव अनन्तमायाप्रचालक भक्तानन्तपदात्रे ते विघ्नेशाय नमो नमः। योगिनां योगदात्रे ते योगानां पतये नमः। युगाकारस्वरूपाय हैकदन्तप्रधारिणे मायाकारं शरीरं ते एकशब्दः प्रकथ्यते। दन्तः सत्ता मे सत्र मस्तकस्ते नमो नमः। मायसत्ताविहीनसत्त्वं तयो योगधरस्तथा। कस्तवां स्तोतुं समर्थः स्यादतस्ते वै नमो नमः। शरणागतपालाय शरणागतवत्सल पुनः पुनः सिद्धिबुद्धिपते तुभ्यं नमो नमः। रक्ष मामेकदन्तसत्त्वं शरणागतमञ्जसा भक्तं भावेन सम्प्राप्तं संसारात्तारयस्व च। गृत्समदुवाच मदासुरः प्रणम्यादौ परशुं यमसन्निभं तुष्टाव विविधैवाक्यैः शस्त्रं ब्रह्ममयं भयात्। मदासुरुवाच नमस्ते शस्त्रराजाय नमस्ते परशो महन् तेजः पुञ्जमयायैव कालकालाय ते नमः। एकदन्तस्य यदुर्यं स्वधर्मस्थापनात्मकं त्वमेव नात्र सन्देहो रक्ष मां शरणागतं। कालरूपसत्त्वमेवेह महाप्रलयसूचकः कः समर्थश्च ते वेग सहने देहधारकः। अथ स त्वां प्रणमाम्येव ज्योतिरूपं महाद्भुतं रक्ष मां भयभीतं वै शरणागतवत्सल। नमस्ते एकदन्ताय मायामायिकरूपिणे सदा ब्रह्ममयायैव गणेशाय नमो नमः। मुसकारूढरूपाय मुसकध्वजिने नमः। सर्वत्र संस्थितायैव बन्धहीनाय ते नमः। चतुर्बाहुधरायैव लम्बोदरस्वरूपिणे नाभिशेषाय वै तुभ्यं हेरम्बाय नमो नमः। चिन्तामणिधरायैव चित्तस्थाय गजानन नानाभूषणयुक्ताय गणाधिपतये नमः। अनन्तविभवायैव अनन्तमायाप्रचालक भक्तानन्तपदात्रे ते विघ्नेशाय नमो नमः। योगिनां योगदात्रे ते योगानां पतये नमः। युगाकारस्वरूपाय हैकदन्तप्रधारिणे मायाकारं शरीरं ते एकशब्दः प्रकथ्यते। दन्तः सत्ता मे सत्र मस्तकस्ते नमो नमः। मायासत्ताविहीनसत्त्वं तयो योगधरस्तथा कस्तवां स्तोतुं समर्थः स्यादतस्ते वै नमो नमः। शरणागतपालाय शरणागतवत्सल पुनः पुनः सिद्धिबुद्धिपते तुभ्यं नमो नमः। रक्ष मामेकदन्तसत्त्वं शरणागतमञ्जसा भक्तं भावेन सम्प्राप्तं संसारात्तारयस्व च। गृत्समदुवाच मदासुरः प्रणम्यादौ परशुं यमसन्निभं तुष्टाव विविधैवाक्यैः शस्त्रं ब्रह्ममयं भयात्। मदासुरुवाच नमस्ते शस्त्रराजाय नमस्ते परशो महन् तेजः पुञ्जमयायैव कालकालाय ते नमः। एकदन्तस्य यदुर्यं स्वधर्मस्थापनात्मकं त्वमेव नात्र सन्देहो रक्ष मां शरणागतं। कालरूपसत्त्वमेवेह महाप्रलयसूचकः कः समर्थश्च ते वेग सहने देहधारकः। अथ स त्वां प्रणमाम्येव ज्योतिरूपं महाद्भुतं रक्ष मां भयभीतं वै शरणागतवत्सल। नमस्ते एकदन्ताय मायामायिकरूपिणे सदा ब्रह्ममयायैव गणेशाय नमो नमः। मुसकारूढरूपाय मुसकध्वजिने नमः। सर्वत्र संस्थितायैव बन्धहीनाय ते नमः। चतुर्बाहुधरायैव लम्बोदरस्वरूपिणे नाभिशेषाय वै तुभ्यं हिरम्बाय नमो नमः। चिन्तामणिधरायैव चित्तस्थाय गजानन नानाभूषणयुक्ताय गणाधिपतये नमः। अनन्तविभवायैव अनन्तमायाप्रचालक भक्तानन्तपदात्रे ते विघ्नेशाय नमो नमः। योगिनां योगदात्रे ते योगानां पतये नमः। युगाकारस्वरूपाय हैकदन्तप्रधारिणे मायाकारं शरीरं ते एकशब्दः प्रकथ्यते। दन्तः सत्तामय सत्र मस्तकस्ते नमो नमः। मायासत्ताविहीनसत्त्वं तयो योगधरस्तथा कस्तवां स्तोतुं समर्थः स्यादतस्ते वै नमो नमः। शरणागतपालाय शरणागतवत्सल पुनः पुनः सिद्धिबुद्धिपते तुभ्यं नमो नमः। रक्ष मामेकदन्तसत्त्वं शरणागतमञ्जसा भक्तं भावेन सम्प्राप्तं संसारात्तारयस्व च। गृत्समदुवाच मदः सुरः प्रणम्यादौ परशुं यमसन्निभं तुष्टाव विविधैवाक्यैः शस्त्रं ब्रह्ममयं भयात्। मदासुरुवाच नमस्ते शस्त्रराजाय नमस्ते परशो महन् तेजः पुञ्जमयायैव कालकालाय ते नमः। एकदन्तस्य यदुर्यं स्वधर्मस्थापनात्मकं त्वमेव नात्र सन्देहो रक्ष मां शरणागतं। कालरूपसत्त्वमेवेह महाप्रलयसूचकः कः समर्थश्च ते वेग सहने देहधारकः। अथ स त्वां प्रणमाम्येव ज्योतिरूपं महाद्भुतं रक्ष मां भयभीतं वै शरणागतवत्सल। नमस्ते एकदन्ताय मायामायिकरूपिणे सदा ब्रह्ममयायैव गणेशाय नमो नमः। मुसकारूढरूपाय मुसकध्वजिने नमः। सर्वत्र संस्थितायैव बन्धहीनाय ते नमः। चतुर्बाहुधरायैव लम्बोदरस्वरूपिणे नाभिशेषाय वै तुभ्यं हेरम्बाय नमो नमः। चिन्तामणिधरायैव चित्तस्थाय गजानना नानाभूषणयुक्ताय गणाधिपतये नमः। अनन्तविभवायैव अनन्तमायाप्रचालक भक्तानन्तपदात्रे ते विघ्नेशाय नमो नमः। योगिनां योगदात्रे ते योगानां पतये नमः। युगाकारस्वरूपाय हैकदन्तप्रधारिणे मायाकारं शरीरं ते एकशब्दः प्रकथ्यते। दन्तः सत्ता मे सत्र मस्तकस्ते नमो नमः। मायासत्ताविहीनसत्त्वं तयो योगधरस्तथा कस्तवां स्तोतुं समर्थः स्यादतस्ते वै नमो नमः। शरणागतपालाय शरणागतवत्सल पुनः पुनः सिद्धिबुद्धिपते तुभ्यं नमो नमः। रक्ष मामेकदन्तसत्त्वं शरणागतमञ्जसा भक्तं भावेन सम्प्राप्तं संसारात्तारयस्व च। इति मदासुरेण प्रोक्ता एकदन्तस्तुतिः समाप्ता।